नाभ्या आसीदन्तरिक्षगो शीर्ष्णोद्यौः समवर्तत पदिभ्यां भूमिर्दिशाः श्रोत्रात्तथा लोका अकल्पयन् चतुष्कोणमण्डलं कृत्वा। तदुपरि नैवेद्यपात्रं निधायो गायत्री मन्त्रेण पात्रान् सम्प्रोक्षयेत। धेनवाः अमृते कृत्य ऋतन्द्वा सत्येन परिखिञ्जामि नैवेद्यं निवेदयामि। ॐ प्राणायो स्वाहा। ॐ अपानायो स्वाहा। ॐ व्यानायो स्वाहा। ॐ उदानायो स्वाहा। ॐ समानायो स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणायो स्वाहा। ॐ अपानायो स्वाहा। ॐ व्यानायो स्वाहा। ॐ उदानायो स्वाहा। ॐ समानायो स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। प्रार्थनापूर्वकं नमस्कारं करोमि। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज के जय।